लौहित्यनिर्जित जपाकुसुमानुरागां पाशाङ्कुशौ धनुरिषूनपि धारयन्तीं ताम्रेक्षणाम् अरुणमान्यविशेषभूषां ताम्बूलपूरितमुखीं त्रिपुरां नमामि। शिवः शक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वमाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयांसं पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलं वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुद्भीनं भजति भसितोद्धूलनविधिम्। अविद्यानाम् अन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनय भयत्रातुं दातुं फलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणामेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेहेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुधा योधनरताः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गान्ते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं सृणिमपि दधाना करतलैः
पुरस्तादास्तां नः पुरमथितुराहो पुरुषिका सुधासिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्ता मणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारसारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयं स्वमात्मानं कृत्वा स्वपि शिवकुलकुण्डे कोहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलय त्रिरेकाभिः सार्धं तव शरणकोणः परिणतः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौस्तुक्यात् अमरललना यान्ति मनसा तपोभिदुष्प्रापामपि गिरीश सायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसूजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धः कुचकलशविस्रस्तसिचया हठात्त्रुट्यत्काञ्चो विगलितदुकूलयुवतयः क्षितौ षट्पञ्चाशद्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टिः चतुरधिकपञ्चाशदनिले दिवि द्विंशत्रिंशन मनसि च चतुष्षष्टिरिति ये मयूखास्तेषाम् अप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्नाशुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघटिकपुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीराद्राक्ष मधुरिमधुरीणा फणितया इन्द्राणां चेतः कमलवनबाल
तपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिला भङ्गरुचिभिः वशिन्याद्याभिस्त्वां सहजननि सञ्चिन्त्ययति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलमोदमधुरैः तनुश्चायाभिस्ते तरुणतरुणि श्रीसरणिभिः दिवं सर्वमूर्वी अरुणिमनिमग्नां स्मरति यः भवन्त्यस्य त्रस्य द्वनहरिणशालीननयनाः सहोर्वश्यावश्याः कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हराधं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशो भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लोष्ट्वान् दृष्ट्या सुखयति सुधाधारसिरय तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णाम् अप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तपश्यन्तो दधति परमाह्लादलहरीं भवानी त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम् त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्नेत स्वमपि वपुरीश स्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः स्थवाग्नामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः
याणां देवानां त्रिगुणजनितानां तव शिवे भजेत्पूजा पूजा तव चरणयोर्या विरचित तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता हेते शश्वन्मकुलितकरो तं समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृश महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपोजल्पः शिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणमशनद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृश सपर्यापर्यात् स्तव भवतु यन्मे विलसितं सुधामप्यास्वाद्य प्रतिभयजरां मृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यत्क्ष्वेलं कबलितवतः कालकलन न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभभिदः कठोरे कोटीरे स्खलसि जहि जम्भारि मकुटं प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः घृणिभिरणिमाद्याभिरभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निः विरचयति नीराजनविधिं चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितत्सत्सिद्धिः प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वनिर्बन्ध अखिलपुरुषार्थैकघटन स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदं शक्तिः कामः क्षितिरथरवि शीतकिरणः स्मरोऽहंसश्चक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः तिस्रूभिः अवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामा वयवतां परं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोग रसिका भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलया शिवाग्नौ जुह्वन्तः सुरभिघृतधार होतिशतै
ईरन्त्वं शम्भो शशिमिहिरवक्षो रुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्वयम् उभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयो मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः स्त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुष चिदानन्दाकारं शिवयुवतिभावेन बिभृशे वाग्नाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनां विषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमान व्यवसिता ययोकान्त्या यान्त्या शशिकिरणसारूप्यसरणे विधूतान्तध्वान्त विलसति चकोरीव जगति समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमद्भ्यपय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहसि महसि क्रोधकलिते दयार्द्राय दृष्टिः शिशिरमुपचारं रचयति तटीत्वं शक्त्या तिमिरपरिपन्थी स्फुरणया स्फुरन्नानारत्नाभरणपरिणधेन्द्र धनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेव्येव शन्तं हरमिहिरतप्तं त्रिभुवनम् आधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यां जग्ने जनकजननी मज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटन्ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाचूरणशबलं चन्द्रशकलं धनुः शौनसीरं किमिति न निबध्नाति धिषणाम् धूनोतोध्वान्तं न स्तुलितदलितेन्दीवरवनं घनस्निग्धाश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो
वसन्त्यस्मिन् मन्ये वलमथनवाटी विटपिनाम् तु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिर द्विषां वृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् अरालै स्वाभाव्यात् अलिकलभसश्रीभिरलकै परीतन्ते वक्त्रं परिहसति पङ्के रुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ते स्मरदहनचक्षुर्मधुलिह आटं लावण्य द्युतिविमलमा भाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्यास उभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमतिराका हिमकरा वो भुग्ने किञ्चित् भुवनभयभङ्ग व्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये संवेतरकरगृहीतं रतिपते प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे सूते सव्यं तव नयनमर्कात्मकतया त्र्यामां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचि समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरी कल्याणी स्फुटरुचिरयोध्या कुवलयै कृपाधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरा विस्तार विजय ध्रुवं तत्त्वन्नाम व्यवहरणयोग्य विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकं कटाक्षौ व्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणम् शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखी सूक्ष्मेराते मयि जननि दृष्टि सकरुणा गते कर्णाभ्यर्णं गरुतैव पक्ष्माणि दधति पुरां हेतुश्चित्त प्रशमरसविद्रावणफले इमे नेत्रे गोत्रधरपतिकुलोत्तं सकलिके तव कर्णकृष्ट स्मरशरविलासं कलयतः
भक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्र त्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजः सत्त्वं बिभ्रत्तमैति गुणानां त्रयमिव वित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहो सन्तो धरणिधरराजन्यतनये त्वदुन्मेषजातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषा स्तवदृशा आपर्णे कर्णे जपनयनपैशून्यचकित निलीयन्ते तोये नियतमनिमेष शफरिक इयञ्च श्रीबद्ध छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशिच विघटय्य प्रविशति शाद्राघीयस्य दरदलितनीलोत्पलरुच दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिरियत वने वाहम्येव समकरनिपातो हिमकरा आरालन्ते पालियुगलं मगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकं शिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणाम् पुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यति अवनिरथमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तिः अमृतलहरी कौशलहरी पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलं चमत्काराश्लाघा चलितशिरसा कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते सौनासा वंशात् स्तुहिनगिरिवंश ध्वजपटी त्वदीयो निदीयो फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितं समृद्ध्य यत्तासां बहिरपि च मुक्ता मणिधरा प्रकृत्या रक्तायास्तव सुदतिदन्तच्छदरुचे प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागा दरुणितं तुलामध्यारोढुं
कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीत् अतिरसतया चञ्चुजडिमा अतस्ते शीतांशो अमृतलहरीमाम्लरुचय पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जिकधिया अविश्रान्तं पत्युः गुणगणकथाम्रेडनजपा जपा पुष्पच्छाय तव जननि जिह्वा जयति सा यदग्रासीनाय स्फटिकदृशदाच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्या अपहृतशिरस्त्रैः कवचिभिः निवृत्तैश्चण्डांश त्रिपुरहरनिर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूर शकला विलीयन्ते मातस्तव वदन ताम्बूल कबला विपञ्च्या गायन्ति विविधमपदानं पशुपते त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यै अपलपिततन्त्री कलरवां निजां वीणां वाणीं निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कथं कारं भ्रूम स्तव चुबकमौपम्यरहितम् भुजाश्लेषा नित्यं पुरदमयितुं कण्टकवती तव ग्रीवा धत्ते मुखकमलनालश्रियमियं स्वतः श्वेतकालगरु बहुलजम्बालमलिन मृणालीलालित्यं वहति यदधोहारलतिका गले रेखास्तेस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवा विराजन्ते नानाविध मधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौतिवदनै नखेभ्यः सत्रस्यन् प्रथममथनादन्धकरिपो चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामोद्योतै नवनलिनरागं विहसतां कराणान्ते कान्तिं कथय कथयाम कथमुमे कयाचिद्वासाम्यं भजतु कलय हन्तकमलं यदि क्रीडलक्ष्मी चरणतललाक्ष रसचणम्
समं देवी स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं न खेदं हरतु सततं प्रस्नुतमुखं यदालोक्याशङ्कात् कुलितहृदयो हासजनक स्वकुम्भौ हेरम्भ परिमृशति हस्तेन झटिति अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधूसङ्गरसिकौ कुमारावद्यापि द्विरदवदना क्रौञ्चदलनौ वहत्यम्बस्तम्भे रमधनुजकुम्भः प्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिकां कुचभोगोबिम्बाधर रुचिभिरन्तर्शबलितां प्रतापव्यामिश्रां पुरदमयितुं कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयकवयिता हरक्रोधज्वालावलिभिः अवलीढेन वपुष गभीरे तेनाभि सरसि कृतसङ्गो मनसि जः समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमा वलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चिज्जननी तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योम प्रविशदिवनाभिं कुहरिणीम् स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजो हुतभुजः रतेर्लीलागारं किमपि तव नाभिगिरिसुते बिलद्वारं सिद्धे गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्ते नारीतिलकशनकैः सृट्यत इव चिरन्ते मध्यस्य त्रुटिततटनीतीरतरुणा समावस्थास्थेम्नो भवतु कुशलं शैलतनये कुचौ सद्य स्विद्य तटघटितकूर्पासभिदुरौ कषन्तौ दूर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गात् अलमिति वलग्नं तनुभुवा त्रिधनद्धं देवी त्रिवलिलवलीवल्लीभिरिव गुरुत्वं विस्तारं क्षितिधरपति पार्वती निजात् नितम्बादच्छिद्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बप्राग्भारः स्थगयति लघुत्वं नयति च
करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामूरोभ्याम् उभयमपि निर्जेत्य भवति सुहृताभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विधिघ्ने जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भो गिरिसुते निषङ्गौ जङ्घेते विषमविशिखो बाढमकृत यदग्रे दृश्यन्ते दशशरफलापादयुगली नखाग्रच्चद्मानः सुरमकुटशाणैकनिशिता श्रुतीनामूर्धनो दधति तव यो शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोपाद्यं पातः पशुपतिजटाजूटतटिनी ययोर्लाक्षलक्ष्मी अरुणहरिचूडामणिरुचिः नमो वाकं भ्रूमो नयनरमणीयाय पदयो तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयति यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्र स्खलनन्मथ वैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानी हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादाय न्यस्तं दृशदि दयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमन्नाय ददतौ कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलं प्रकृत्या मूकानामपि च कविताकारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसताम्
ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दार स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणा षट्चरणताम् पादन्यासक्रीडा परिचयमिव रब्धुमनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितः छलदचक्षाणं चरणकमलं चारुचरिते अराल केशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभा कुचतटे भृशं तन्वी मध्ये पृथुरुरसिजारोहविषये जगत्त्रातुं शम्भो जयति करुणा काचिदरुणा पुररातेरन्तः पुरमसि ततस्त्वच्चरणयो सपर्यामर्याद तरलकरणा नाम सुलभ तथा हेते नीता शतमखमुखां सिद्धिमतुलां तव द्वारोपान्ता स्थितिभिरणिमाद्याभिरमरा गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छाय घटितकपटा प्रच्छदपट त्वदीयानां भासां प्रतिफलनरागा ऋणतय शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम् कलङ्ककस्तूरि रजनिकरबिम्बं जलमयं कलाभिकर्पूरैः मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पति कैरपि धनै महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणी मागमविदो हरे पत्नीं पद्मां हरसहचरी मुद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामायवेश्वं भ्रमयसि परब्रह्ममहिषी सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशो व्यतिकरः परानन्दभीख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः
दिवसकरनीराजनविधिः सुधासुते चन्द्रोपलजललवैरघ्यरचना स्वकीरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिः स्तव जननि वाचां स्तुतिरियम्।